देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णं पिङ्गाक्षम् गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं तथाष्टकम् तमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्धं य पटेन्नरः न च विघ्नभयं तस्य सर्वासिद्धिकरं प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम् जपे गणपति स्त्रोत्रम् शरी भर्मा से फलम् लभे सम्वेद सरेण सिद्धिम् च लब्धे नात्र सम्शयां अष्टभ्यो ब्राह्मणि भष्चो लिखितवाम्यः समर्पये तस्च विद्याम् चेत्सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कष्टनाशनं नाम श्रीगणपतिस्तोत्रं सम्पूर्णम्